व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इत्यामुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः सर्वेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः यथा जानन्ति महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य तत्रापि द्वितीयाह्निकस्य व्याख्यानं चलति। अद्य जानपद कुण्डगोडस्थल भाजनागकालनीलकुशकामुककवराद् वृत्यमत्रा वपना कृत्रिमाश्राणस्तौल्यवर्णानाच्छादनायो विकार मैथुनेच्छा केशवेषेषु इति सूत्रविषये पूर्वं विचारो भविष्यति। अनन्तरं भूतो गुणवचनात् तस्य अनन्तरं पुंयोगादाख्यायाम् एवं एतेषां सूत्राणां विचारः यथासमयं भविष्यति। तत्रादौ विचार्यते काशिकादृष्ट्या अयं तत्र विचारः भवति। अत्र यदेतत् सूत्रमस्ति जानपद गोडस्थल भाजनागकालनील कुशकामुककवराद् वृत्यमत्रा वपना कृत्रिमाशरणस्थौल्यवर्णानाच्छादनायो विकारमैथिनेच्छ केशवेषेषु तस्य विषये पूर्वं विचारः भवति। एते जानपदादयः प्रातिपदिकसंज्ञाः शब्दाः एकादश वर्तन्ते। तत्र तेभ्यः जनपदादिभ्यः एकादशभ्यः प्रातिपदिकेभ्यः एकादशसु वृत्तिषु अर्थेषु वृत्त्यादि अर्थेषु तत्र यथा जानपद कुंड गोडस्थल गोणस्थल भाज नाग काल नील कुश कामुक कवर एते शब्दाः सन्ति। एतेभ्यः वृत्ति अमत्र वपन कृत्रिम एवं इत्यादि अर्थेषु एतेषां प्रयोगः भवति। अत्र एतेषु अर्थेषु अत्र क्रमशः यथासंख्यं गीष् प्रत्युत क्रमशः यथासंख्यम् अनुदेशः समानां समसम्बन्धिर्विधिर् यथासंख्यं स्यात् इति रीत्या एतेषां तादृशानां प्रयोगः अत्र भवति। अत्र यथा जानपदी भवति वृत्तिश्चेत् अत्र जनपदे यस्याः वृत्तिः यस्य वृत्तिर्वर्तते सा वृत्तिः जानपदी भवति। जनपदे भवा वृत्ति जानपदी। अत्र वृत्त्यर्थे जनपद शब्दात् यद्यपि अत्र अण् प्रत्ययः भवति अनन्तरम् अत्र अनेन सूत्रेण अत्र ङीष प्रत्ययः भवति। अतः जानपदी अत्र ङीष प्रत्ययः। यत्र वृत्त्यर्थः नास्ति कश्चन भिन्नः अर्थः वर्तते तत्र स्त्रीत्वविवक्षायां यद्यपि तत्रापि जानपदी इति भवति किन्तु तत्र किं भवति अत्र ङीप प्रत्ययः भवति टिड्ढाण इति सूत्रेण। यतो हि उत्सादिभ्यो ऐ इति सूत्रेण अत्र ऐ प्रत्ययः वर्तते।
वृत्ति विषय अत्र ङीष प्रत्ययः वर्तते। एवं रीत्या अत्र यदा वृत्तिः तदा अत्र ङीष प्रत्ययः ङीष इत्यत्र सन्तोदात्तः भवति। यदा अय् प्रत्ययः भवति तदा अत्र ङीप् प्रत्ययः तेन तत्र आद्युदात्तः भवति, अन्त्यः अनुदात्तः भवति। स्वरे विशेषः उत्सादि पाठात् अय् कृते गीपाद्याद्युदत्तं भवति, कुण्डी भवति अमत्रं चेत्। एवं कुण्ड शब्दात् यदा अमत्र इत्यर्थः अत्र सूच्यते, अमत्र इत्यस्य अर्थः भवति भाजनम्, अमत्रं भाजनम्। तदा अमत्र शब्दात् अमत्रार्थे विद्यमानात् कुण्ड शब्दात् अत्र ङीषि कृते कुण्डी इति भवति। भिन्नार्थे अत्र कुण्डा इति रूपं जायते, तत्र टाप् भवति। एवमेव गोण शब्दः वर्तते। गोण शब्दः यत्र वपनार्थे वर्तते, यदा तदा वपनार्थे गोण इति शब्दस्य आवपनार्थे आवपनार्थे इत्यस्य विद्यमानात् अत्र गोण शब्दात् ङीषि कृते गोणी इति भवति, गोणी आवपनम्। एवं आवपनम् इत्यस्य धान्यादीनाम् आवपनम् इत्यर्थः। भिन्नार्थे गोणा इति भवति। एवं अत्र गोणस्थल स्थल शब्दः वर्तते। स्थल शब्दात् कृत्रिमार्थे अत्र स्थाली इति भवति, स्थली इति भवति, स्थली इति भवति ङीप्। एवं यदा अत्र कृत्रिमार्थेन अकृत्रिमा इति चेत् तर्हि अत्र स्थल तत्र वपन अकृत्रिम इत्यर्थे तत् स्थली इति भवति, कृत्रिम इत्यस्य स्थला इति भवति, तत्र टाप् प्रत्ययः जायते। एवं भाज शब्दात् तत्रापि यदा आश्राण अर्थः भवति, आश्राण इत्यर्थः, तदा अत्र श्राण श्रापाके स्थान पाकादिकं भवति। एवं अत्र श्राण भाजी भवति, श्राणा चेत् श्राणानां पक्व इत्यर्थे तत्र भाजी इति रूपं भवति, अन्यथा भाजा इति भवति अपक्वादि अर्थे से। एवं स्थौल्यार्थे नागी इति भवति, भिन्नार्थे नागा इति भवति। नाग शब्दः अत्र गुणवाचकः वर्तते। स्थौल्ये ङीष् प्रत्ययः अनेन सूत्रेण जायते, अन्यत्र गुणे एव अत्र टाप् भवति, तेन स्थाल तत्र नागा इति जायते। जातिवाचकः यः नाग शब्दः वर्तते जातिलक्षणः ङीष एव भवति, नागी इति, काली इति। एवं काली इति वर्ण विषये कृष्णवर्ण विशिष्टा या स्त्री वर्तते सा काली भवति, भिन्नार्थे तत्र काला इति जायते। एवं अत्र नीली आच्छादनं, नीली भवति आच्छादनं चेत् अत्र आच्छादनार्थे अत्र नील शब्दात् ङीषि कृते नीली इति रूपं जायते, भिन्नार्थे नीला इति भवति। न च सर्वेस्मिन् आच्छादने इष्यते किं तर्हि नीलादोषधौ प्राणिनिचौ। न सर्वस्मिन् आच्छादने इष्यते, सर्वेषु अर्थेषु अत्र आच्छादने एव तत्र नील शब्दस्य प्रयोगः न भवति। कार्यमित्थमस्ति तत्र नीलाद औषधौ प्राणि च, नील शब्दात् औषधि विषये प्राणि विषये एव तत्र आच्छादनं भवति। नीली औषधि, नीली गौ, नीली बडवा एवं रूपेण प्राणिवाचक। संज्ञायां नीली नीला इति संज्ञां विकल्पेन भवति। कुशी भवति अयोविकारश्चेत्, अयोविकार विषये तत्र कुशी इति भवति रूपं, भिन्न विषये कुशा इति भवति। एवं काम मैथुनेच्छायां कामकी इति उच्यते, सामान्य रूपेण कामुका इत्युच्यते। मैथुनेच्छावती भण्यते, नेच्छा मात्रम्। कबरी भवति केशवेशश्चेत्, केशवेशः कबरी इति कथ्यते, भिन्नार्थे अत्र कबरा इति रूपं जायते। तो इत्थम् एतत् सूत्रस्य व्याख्यानं काशिकाकारेण विहितम् अस्ति। अधुना पश्यामस्तावत् भाष्यदृष्ट्या कीदृशः विचारः। भाष्यकारः सामान्य विषयं न तत्र व्याख्याति, यत्र कश्चन तत्र नूतनः विषयः तं विषयम् आदाय
भाष्यकारस्य सम्मतिर्भवति। यथा अत्र नीलशब्दात् अत्र यः अत्र ङीष प्रत्ययः भवति सः तत्र नीलशब्दात् ङीष प्रत्यय विषये कथितमस्ति यत् अत्र आच्छादन विषये एव नीली इत्यस्य प्रयोगः जायते, किन्तु भाष्यकारः कहते नीलात् औषधौ इति वक्तव्यम्। नीली औषधि अर्थात औषधि विषयेपि नीली इति प्रयोगः भवति, नील शब्दात् ङीष प्रत्ययः भवति इति नीलात् औषधौ इति वक्तव्यं। नीली औषधि अर्थात आच्छादने अर्थे तो भवत्येव, औषध्यर्थेपि नील शब्दात् ङीष प्रत्ययः भवति। एवमेव प्राणिनि च इत्यपि वार्तिकमस्ति। प्राणि विषयेपि तत्र नीली इति शब्दस्य प्रयोगः भवति। नीली गौः नीली बडवा इति प्रयोगः अत्र जातः, यस्य स्मरणं तत्र काशिकाकारेण विहितम्। एवं अग्रे वार्तिकं वर्तते वा संज्ञायामपि ङीष प्रत्ययः भवति, किन्तु विकल्पेन भवति। यथा नीली नीला कस्याश्चित् नाम नीली इति भवति, कस्याश्चित् तत्र नीली इति प्रयोगः भवति, नीला इति प्रयोगः भवति। संज्ञायां तत्र द्वैविध्यम् अस्ति। एवं रूपेण एतत् सूत्रस्य व्याख्यानम् अत्र जातं वर्तते। अग्रे सूत्रं वर्तते वोतो गुणवचनात्। वोतो गुणवचनात् इस सूत्रस्य व्याख्यानं काशिकाकारः विदधाति। अत्र गुणवचनात् इति शब्दः वर्तते। गुणवचनात् शब्दस्य कः अर्थः? गुणम् उक्तवान् इति गुणवचनः, अर्थात अत्र कर्तरि ल्युट् प्रत्ययः वर्तते बाहुलकात् गुणवाचकात्। गुणम् उक्तवान् इति गुणवचनः अर्थात गुणवाचकः, या गुणं वक्ति इति गुणवचनः ल्यु प्रत्ययः एवमपि वक्तुं शक्यते। गुणं तत्र वक्ति इति वचनः, गुणस्य वचनः इति गुणवचनः। अत्र वक्ति इति वचनः एवं अत्र नन्दगिरिपचादिभ्यो लोढेन च इति ल्यु प्रत्यय कृते सति वचनः इति रूपं निष्पद्यते। अनन्तरम् अत्र समासः कर्तिकरणो कृति इति सूत्रेण षष्ठी वर्तते। तत्र समासे सति गुणवचनः इति शब्दः निष्पद्यते। गुणवचनात् प्रातिपदिकात् अर्थात गुणवाचकात् प्रातिपदिकात् उकारान्तात् स्त्रियां वा ङीष प्रत्ययः भवति, विकल्पेन प्रत्ययः। यथा पटु शब्दः, मृदु शब्दः, एते पृटु शब्दाः मृदु शब्दाः एवं भूताः शब्दाः ये सन्ति ते गुणवाचकाः। पटुत्व गुणविशिष्टा स्त्री, मृदुत्व गुणविशिष्टा स्त्री एवं रूपेण एतस्य विग्रहः भवति। तत्र पटु शब्दात् तत्र ङीष प्रत्यय कृते सति विकल्पेन पट्टु इति भवति। ङीष भावे अत्र पटुः इति जायते। एवं मृदु मृत्यु एवं रूपेण सर्वत्र ज्ञातव्यं वर्तते। अत्र उकारान्तात् इति उक्तं वर्तते। वा उतः गुणवचनात् इति तत्र छेदः। तर्हि अत्र उकारात् इति कथं वदति? शुचिरियं ब्राह्मणी, अत्र शुचि शब्दः यद्यपि गुणवाचकः तथापि इकारान्तः वर्तते, अर्थात् तत्र ङीष प्रत्ययः न भवति। उतः इति न चेत् इति न कथितः स्यात् तर्हि अत्रापि ङीषति शुचिः शुचि इति शुचिः इति रूपद्वयं स्यात्, किन्तु अत्र उकारान्तः अयं शुचि शब्दः नास्ति, अतः अत्र ङीष प्रत्ययः न भवति। गुणवचनात् इति किम्? आखु। आखु शब्दः यद्यपि स्त्रीत्ववाचकः अपि वर्तते, उकारान्तोऽपि वर्तते, किन्तु अयं शब्दः गुणवाचकः नास्ति, अतु द्रव्यवाचकः वर्तते। आखुर्नाम मूसकः। अतः अत्र एतस्मात् शब्दात् अत्र उकारान्तत्वेपि स्त्रीत्वे वर्तमानत्वापि अगुणवचनत्वात् अत्र ङीष प्रत्ययः न भवति। एवं वसु शब्दात् गुणवचनात् गीवाद्युदात्तार्थम्। तो गुणवचनात् वसु शब्दात् गुणवाचकः यः वसु शब्दः वर्तते, अत्र ङीप प्रत्ययः भवति, ङीष प्रत्ययः न भवति। कथमिति चेत् आद्युदात्तार्थम्। यदा अत्र ङीप् प्रत्ययः भवति तर्हि अन्तः अनुदात्तः भवति। अनुदात्तौ सुप्पितौ इति सूत्रेण।
अनन्तरम् अत्र तत्र आदिः उदात्तः भवति यदि वस्वी इति रूपं जायते खरु संयोग उपधात् प्रतिषेधो वक्तव्यः खरु शब्दात् संयोग उपधात् शब्दात् यत्र उपधायां संयोगः वर्तते तत्रापि तत्र नीश प्रत्ययः न भवति गुणवाच्यकत्वे यथा खरु खरु रियं ब्राह्मणी अत्र खरु शब्दः यः वर्तते सः गुणवाचकः वर्तते अतः अत्र अस्मात् शब्दात् खरु संयोग उपधात् अत्र खरु रियं ब्राह्मणी अत्र खरु शब्दः गुणवाचकः अतः अत्र यद्यपि भवतो गुणवचनाय सूत्रेण ङीष् प्रत्ययस्य प्राप्तिर्भवति किन्तु अनेन वार्तिकेन निषेधात् अत्र खरुः इत्येव रूपं जायते खरुः इयं ब्राह्मणी एवं पाण्डुशब्दः अयमपि पाण्डुशब्दः गुणवाचकः किन्तु अत्र उपधायां संयोगः भवति णकार ढकारयोः संयोगः समाद्धेतुः अत्रापि न जायते एवं रूपेण अत्र तत्र विचारः समजातः अग्रे तावत् एतस्मिन् विषये अग्रे तावत् विचारः भवति सत्ते निविशते पैति पृथक् जातिषु दृश्यते आधेयश्चाक्रियाजश्च सोऽसत्त्व प्रकृतिर्गुणः इति एकं तत्र पद्यं वर्तते सत्ते निविशते अपैति अर्थात किम एतस्य तात्पर्यम् अर्थात द्रव्य विषये यह गुणः भवति सत्वं द्रव्यं तो सत्वे निविशते द्रव्ये निविशते अपैति अपैति नाम तत्र अपगच्छति ततः गच्छत्यपि कदाचित् भवति कदाचित् न भवति इत्यर्थः पृथक् जातिषु दृश्यते जातिषु पृथक् पृथक् दृश्यते इति तात्पर्यम् पृथक् पदं पृथक् भूतासु जातिषु इत्यर्थः पृथक् भूतासु जातिषु दृश्यते पृथक् जातिषु पृथक् पृथक् दृश्यते या पृथक् पृथक् जातिषु दृश्यते आधेयश्च अयं गुणः आधेयः भवति अक्रियाजस्य क्रियाजन्यः न भवति एवं भूतः गुणः असत्त्व प्रकृतिः अर्थात् असत्त्वरूपः भवति सत्त्वरूपः न भवति एवं रूपेण गुणस्य लक्षणम् अत्र काशिका ग्रन्थे काशिकाकारेण विहितं वर्तते पश्यामस्तावद् वयं भाष्यग्रन्थे कीदृशः विचारः एतस्य सूत्रस्य वर्तते गुणवचनात् इत्युच्यते को नाम गुणः यतो हि गुणवाचकात् प्रातिपदिकात् स्त्रियां द्योत्ये अत्र ङीष प्रत्ययः भवति इति सूत्रार्थः पूर्वं कथितः वर्तते तत्र कः शब्दः एवं भूतः यः गुणं कथयति को नाम गुणः पूर्वं गुणः एव कः भवति यं सः शब्दः कथयति अत्र कथम अत्र अयं शब्दः अयं गुणः यस्य वाचकः अयं शब्दः इत्यस्य ज्ञानं स्यात् कारणं किं वर्तते यत्र गुणवत्री द्रव्ये वर्तमानात् प्रातिपदिकात् इत्यस्य लाभः तदैव स्यात् यदा कश्चन कश्चन गुणः भवेत् इत्येतदर्थम् अत्र बहुधा प्रश्नः वर्तते यतो हि व्याकरणशास्त्रे गुण इति पदेन अदेङ् गुणः इत्येव प्रसिद्धं वर्तते अदेङ् गुणः तो अदेङ् ग्रहणं न भवति एतदर्थं यस्य गुणस्य हि भावात् इति सत्वात् अत्र कश्चन गुणशब्दः भिन्नः एव वर्तते
अतः तद्विषये अत्र दर्शयति भाष्यकारः सत्ते निविशते पैति पृथक् जातिषु दृश्यते आधेयश्चाक्रियाजश्च सो सत्व प्रकृतिर्गुणः। अर्थात द्रव्यम आश्रयते, अर्थात यस्य आश्रयः द्रव्यम भवति, द्रव्यात् निवर्तते, भिन्न भिन्न जातीयेषु तसः दृश्यते अपि। अतः अत्र ज्ञायते यत्र जातिः तत्र गुणः नास्ति, जातिः भिन्नः गुणः भिन्नः। सा जातिः द्रव्ये स्थिता न द्रव्यं कदाचित् जिहाति, अर्थात सदैव द्रव्ये जातिर्भवति। न च भिन्न जातीयानि द्रव्याणि तत्र निविशन्ते, यद्यपि गवाश्वादिषु प्राणित्वम् अस्ति, प्राणित्व जाति अस्ति सर्वत्र, तथापि प्राणित्वेन तेषाम् एकजातीयत्वम् एव सिद्ध्यति। एवं या क्रिया वर्तते तदपि द्रव्यं नास्ति, क्रिया भिन्ना गुणः, क्रिया भिन्ना गुणः भिन्नः, क्रियापि द्रव्ये निविशते कदाचित् द्रव्यान् निवर्तते, यतो निष्क्रियं हि द्रव्यं कदाचित् भवति, कदाचित् सक्रियं भवति। एवं भिन्न जातीयानि च द्रव्याणि आश्रयन्ते। अतः अत्र यह गुणः सः जातिर्नास्ति, क्रिया नास्ति, क्रियातः भिन्नः जातेः भिन्नः गुणः। एवं द्रव्ये निविशते कदाचित् द्रव्यान् निवर्तते, निष्क्रियं हि द्रव्यं कदाचित् भवति सत्क्रियं। भिन्न जातीयानि च द्रव्याणि आश्रयन्ते, यथा उत्पाद्यः यथा घटादेः पाकजः रूपादिः, अक्रियाजः अनुत्पाद्यः यथा काशादेर् महत्वादिः, अत्र अक्रियाजः वर्तन्ते। क्रिया तु उत्पाद्या इति न नित्या, तस्याः द्वैविध्याभावात् गुणत्वाभावः। एवं तो द्रव्यस्यापि गुणत्वं प्राप्नोति। अवयविद्रव्यम् अवयवद्रव्येषु निविशते, अवयवद्रव्यम् अवयवद्रव्येषु निविशते। असमवायि कारण संयोग निवृत्तौ च विनाशात् ततः अपैति अपि। एवं भिन्न जातीषु हस्तपादिषु अत्र दृश्यते, तदा उच्यते दुविधं च द्रव्यं भवति, नित्यम् अनित्यं च। इति जाति रूपः यथा अत्र घटः, तो घटः अत्र द्रव्यः जात्याश्रय रूपः अनित्यः, किंतु निष्ठया जाति घटत्व रूपा सा नित्या। अतः अत्र जाति रूपं यद्द्रव्यं तन्नित्यम्। एवं तत्र व्यक्ति रूपं यद्द्रव्यं तत् अनित्यम्। अतः उच्यते द्विधं च तन्नित्या नित्यभेदेन निरवयवस्य द्रव्यस्य आत्म परमाणुवादेर्नित्यत्वात् अवयव द्रव्यस्य अनित्यत्वात् इति तत्र कैयटेन समाहितम्। अत्र पृथक् जातिषु इत्यत्र असमासः, अत्र समासः नास्ति। तेन अत्र सर्वेषां तादृशः सम्बन्धः भवति। तेन अत्र विचारः जायते यत् आधेयश्च क्रियाजश्च असत्व प्रकृति, यह आधेयः भवति सर्वदैव, आधारः न भवति, आश्रयः न भवति, अक्रियाजश्च क्रियाजन्यः न भवति, स्वतः एव जन्यते स्वयं निवर्तते। असत्व प्रकृति अर्थात् सत्वं द्रव्यं, तस्य द्रव्य प्रकृतिर्न भवति तस्य कदाचिदपि। एवं व्यभूतः यः वर्तते सः गुणः कथ्यते इति गुणशब्दस्य आशयम् उक्तवान् भाष्यकारः कैयटश्च। अग्रे तावत् अपरं लक्षणं गुणस्य वक्ति भाष्यकारः अपर आह उपैत्यन्यज्जहात्यन्यदृष्टो द्रव्यान्तरेष्वपि
वाचक सर्वलिंगानां द्रव्यात् अन्यः गुणः स्मृतः। कः गुणः? अन्यत् उपैति अन्यत् जहाति, अन्यत् उपैति प्राप्नोति, अन्यत् जहाति त्यजति। द्रव्यांतरेष्वपि दृष्टः, यथा श्वेतं वस्त्रं, श्वेतः घटः, श्वेता शाटी, श्वेतं भक्तं, श्वेतं मिष्टान्नम एवं रूपेण श्वेत शब्दः विविधेषु द्रव्येषु लभ्यते। एकं त्यजति, यथा रक्तः घटः, पीतः घटः, श्वेतः घटः। श्वेतः घटः इत्युक्ते श्वेतं तत्र तं घटम् उपैति श्वेतगुण विशिष्टं, पीत घटम नील घटम रक्त घटम जहाति एवं उपैति अन्यत् जहात्यन्यत्। दृष्टः द्रव्यांतरेषु भिन्न द्रव्येष्वपि दृष्टः। सर्वलिंगानां वाचकः, सर्वलिंगानां वाचकः अपि भवति। यथा रक्तं वस्त्रं, रक्तः रक्तं वस्त्रं, रक्तः घटः, रक्ता शाटी। तत्र एक एव रक्त शब्दः यदा विशेषणं भवति वस्त्रस्य तदा नपुंसकं जायते, यदा घटस्य विशेषणं भवति तर्हि पुल्लिङ्गः भवति, यदा शाटिकायाः विशेषणं भवति तदा स्त्रीलिङ्गः भवति। एवं रूपेण सर्वलिङ्गानां वाचकः। द्रव्यात् अन्यः, यः द्रव्यः द्रव्यं न भवति, एवं जातिर्न भवति, एवं भूतः पृथक्तया विद्यमानः यः वर्तते सः गुणः इति कथ्यते। एवं रूपेण एतस्य विवेचनम् अत्र कृतं वर्तते एतस्मिन् लक्षणे। अत्र सर्वधर्मस्य वाचकत्वस्य अर्थे आरोपात् वाचकः इति अत्र कथितः। द्रव्यात् अन्यः यथोक्त लक्षणयुक्तत्वे द्रव्यत्वं नास्ति इति न वक्तुं शक्यते। इत्थम् अनेन आचरितम्। गुणवचनात् गीवाद्युदात्तार्थः। अत्र गुणवचनात् गीप प्रत्ययः भवति। किं प्रयोजनम्? आद्युतार्थः। आद्युदात्ताः प्रयोजयन्ति वस्वी पट्वी इति। अत्र गुणवाचकः यः शब्दः वर्तते तस्मात् गीप प्रत्ययः भवति। किमर्थं भवति? उदात्तार्थं। यदा अत्र तेन वस्वी इति शब्दः, पट्वी इति शब्दः, एवं रूपेण अत्र गीप प्रत्ययः अपि कथितः वर्तते। अग्रे तत्र खरु संयोगोपध प्रतिषेधः च। खरु शब्दः यः वर्तते एवं संयोगोपधः यः शब्दः वर्तते तत्र प्रतिषेधः वक्तव्यः, तत्र समुचितं न प्रतीयते। अतएव खरुरियं ब्राह्मणी पाण्डुरियं ब्राह्मणी इत्यत्र प्रयोगः भवति, अत्र ङीष् प्रत्ययः न जायते। तथापि अत्र एवं भूतः प्रयोगः अत्र कथितः वर्तते। एवं एतस्य सूत्रस्य व्याख्यानम् अत्र सञ्जातम्। अग्रे सूत्रं वर्तते पुंयोगादाख्यायम्। पुंयोगादाख्यायम् इति सूत्रस्य विषये किं प्रतिपादितं तावत् काशिकाग्रन्थे पूर्वं तत्र विचारं कुर्मः, अनन्तरं भाष्यदृष्ट्या विचारः भविष्यति। अत्र पुंयोग इति शब्दस्य कः अर्थः? पुंसा योगः पुंयोगः, अर्थात पुरुषेण सह संबंधः। पुंसा पुरुषेण योगः संबंधः इति पुंयोगः। पुंयोगात् हेतोः यत् प्रातिपदिकं स्त्रियां वर्तते, अर्थात पुरुषेण सह संबंधात् यत् प्रातिपदिकं स्त्रियां वर्तते स्त्र्यर्थं कथयति। तस्मात् तत्र पुंसः योगः यस्मिन् इति पुंयोगः। पुंयोगात् प्रातिपदिकात् स्त्रियां ङीष प्रत्ययः भवति। यथा गणकस्य स्त्री गणिकी, अत्र तो गणक शब्दः, गणकस्य स्त्री स्त्रिया सह संबंधः वर्तते गणकस्य इति कृत्वा अत्र गणक शब्दः
स्त्र्यर्थम कथयति फलतः अत्र ङीष प्रत्यय सति गणिकी इति रूपं जायते। एवमेव महामात्रेण महामात्रस्य स्त्री महामात्री, पृष्ठस्य स्त्री पृष्ठी, प्रचरस्य स्त्री प्रचरी एवं रूपेण सर्वत्र ज्ञातव्यं भवति। पुंसि शब्द प्रवृत्ति निमित्तस्य संभवात् पुं शब्दा एते तद योगात् स्त्रियां वर्तन्ते। पुंसि प्रवृत्ति निमित्तस्य संभवात् पुल्लिंगे एतेषां प्रवृत्ति शब्द प्रवृत्ति निमित्तस्य संभवात् एते पुंवाचकाः शब्दाः वर्तन्ते। पुंयोगात् यदा ते स्त्रियां वर्तन्ते तदा एतेभ्यः ङीष प्रत्ययः जायते इति काशिकाकारः व्याख्यातवान्। अग्रे तावत् कथयति काशिकाकारः पुंयोगादिति किम् देवदत्ता देवयज्ञदत्ता। पुंयोगादिति किम् यथा देवदत्तस्य स्त्री या देवदत्तस्य स्त्री देवदत्ता यज्ञदत्ता स्त्री यज्ञदत्ता एवं रूपेण तेषां प्रयोगः तात्पर्यतः नास्ति। अपितु अत्र देवदत्त शब्दः कस्याश्चित् देवदत्ता इति नामधेयं वर्तते। यज्ञदत्ता इति नामधेयं वर्तते। देवेन देवदत्ता देवेन देवाराधनेन दत्ता लब्धा इति देवदत्ता। यज्ञकर्मणा या दत्ता वर्तते सा यज्ञदत्ता। एवं रूपेण अत्र देवदत्त शब्दः यज्ञदत्त शब्दः यदा पुंयोगेन वर्तते स्त्रियां साक्षात् वर्तते तदा अत्र ङीष् प्रत्ययः न भवति अपितु टाप् भवति न देवदत्ता यज्ञदत्ता इति। आख्याग्रहणं किं परिसृष्टा प्रजाता। अत्र परिसृष्ट शब्दः परिसृष्टि शब्दः प्रजातृ शब्दः इति सर्वेपि शब्दाः अत्र पुंयोगेन वर्तन्ते। अतः अत्र पुंयोगाभावात् एतेभ्यः किं भवति अत्र पुंयोगात् एते शब्दाः स्त्रियां वर्तते न तु पुमांसम् आचक्षते। पुंयोगात् एते शब्दाः स्त्रियां वर्तते न किन्तु पुमांसं न कथयन्ति। अतएव अत्र परिसृष्टा प्रजाता इत्यत्र आख्याग्रहणे अभावे अत्र स्त्रिय यद्यपि एतेभ्यः शब्देभ्यः अत्र ङी प्रत्ययः न भवति। एते पुंयोगात् एते शब्दाः स्त्रियां वर्तन्ते किन्तु न तु पुमांसम् आचक्षते। गोपालिकादीनां प्रतिषेधः गोपालक स्त्री गोपालिका इत्यादौ अत्र प्रतिषेधः अर्थात् टाप् एव भवति। सूर्यात् देवतायां चाप् वाच्य सूर्यस्य स्त्री देवता सूर्या एवं रूपेण टापि सति एतत् प्रयोगः निष्पद्यते। देवदत्तायाम् इति देवतायां किं सूरी। अत्र देवता विषये यस्य प्रयोगः न भवति। एवं भूता काचन या वर्तते सूर्यस्य स्त्री तत्र सूरी इति रूपं भवति कुन्ती इत्युच्यते। एवं रूपेण एतस्य सूत्रस्य विषये विचारः भाष्यिकाग्रन्थे विहितः वर्तते। भाष्ये तावद् वयं पश्यामः भाष्ये कीदृशः विचारः जायते। पुंयोगादाख्यायाम् अत्र अतिव्याप्तिवारणार्थम् एतद्वार्तिकं प्रयुज्यते। गोपालकादीनां प्रतिषेधः गोपालकादीनां प्रतिषेधो वक्तव्यः। गोपालकस्य स्त्री इति विग्रहे अत्र टाप् प्रत्ययः भवति ङीष् प्रत्ययः न भवति। तेन गोपालिका पशुपालिका इत्येव रूपम् अत्र प्रसिद्धं वर्तते। गोपालकादीनां प्रतिषेधः किं तात्पर्यम् एतस्य। गोपालकादीनां गोपालिका तत्र गोपालिका इत्यत्र गोपालकस्य स्त्री गोपालिका यत्र प्रतिषेधे सति यत्र टाप् एव भवति ङीष् प्रत्ययः न भवति। किं पुनः इह उदाहरणं तर्हि पुंयोगादाख्याम् इत्यस्य उदाहरणं किं स्यात्। तो पृष्ठस्य स्त्री पृष्ठी प्रचरस्य स्त्री प्रचरी एवं रूपेण एतस्य स्वरूपं जायते।
पुनः अत्र शंका भवति कथं पुनः अयं पृष्ठशब्दः अकारान्तः स्त्रियां वर्तते पृष्ठशब्दः अकारान्तः अयं स्त्रियां कथं वर्तते कथं स्त्रीलिंगे एतस्य प्रयोगः भवति एतस्मिन् विषये अत्र कैयटः किञ्चित् एतत् भाष्यं व्याख्याति पुंयोगादाख्यावित्यस्य पुंसः योगः पुंयोगः तस्मात् हेतोः यत् प्रातिपदिकं स्त्रियां वर्तते ततः ङीष प्रत्ययः करणीयः अत्र पुंयोगादाख्यामित्र आख्याग्रहणं कृतं वर्तते तस्य किं तात्पर्यम् आख्याग्रहणं गुणभूतेनापि पुंसा सम्पद्यते आख्याग्रहणे या गुणभूतः अपि वर्तते सोऽपि पुंसा सम्पद्यते अन्येन सम्बन्धः तस्य अभावात् यथा गणकादयः शब्दाः पुंयोगात् स्त्रियां वर्तमानः न पुंयोगस्य आख्या भवन्ति स्त्रियां च पुंयोगमन्तरेण न प्रवर्तते स्त्रिया इति नाख्याः इति कथितं वर्तते पुंयोगात् स्त्रियां वर्तमानानां स्त्रीं प्रति आख्यात्वम् अव्यभिचारान् न विशेषणं विशेषणस्य प्रयोजनं प्रजाता प्रसूता इत्यादि ङीषनिवृत्तिः एवं रूपेण एतस्य विचारः अत्र सञ्जातः पुंयोगात् स्त्रियां वर्तमानानां स्त्रीं प्रति आख्यात्वम् अव्यभिचारात् न विशेषणं पुंविशेषणस्तु प्रयोजनं प्रजाता प्रसूता इत्यत्र ङीषनिवृत्तिः भवति प्रसूतादयोः पुंयोगात् स्त्रियां वर्तते पुंवांशं तु नावचक्षते गोपालिकादीनां सिद्धये इति वाक्यार्थम् अत्र वर्तते एवं किं पुनरुक्ति यदि पृष्ठादिशब्दाः पुंसि व्युत्पाद्यते तदा स्त्रीवृत्तिर्न स्यात् अथ तत्सामर्थ्याचरणात् प्रस्थानादिक्रियां प्रति कर्तृत्वमाश्रित्य स्त्रियां व्युत्पाद्यते तदा अंतरंगत्वाट्टापि कृतेषु उत्पत्तौ सत्यां समासे कृते अकारान्तत्वाभावात् अत्र ङीष प्रत्ययः न स्यात् इति धिया अत्र कथं पुनः पृष्ठशब्दः अकारान्तः स्त्रियां वर्तते इति प्रश्नः अत्र सञ्जातः एतस्मिन् विषये समाधानत्वेन वदति भाष्यकारः तस्येदम् इत्यनेन अभिसम्बन्धेन पृष्ठस्य इदम् एवं रूपेण अत्र विग्रहः यथैव हसौ तत्कृतान् स्नानोद्वर्तन परिशेषकान् लभते एवं पृष्ठशब्दमपि लभते यथा अत्र अन्य शब्दाः तथा एवमपि लभते तत्रापि एवं रीत्या अत्र विचारः चलति पुंयोगादाख्यायां तद्धित लुग् वचनं पुंयोगादाख्यायां तद्धित लुग् वक्तव्यः तस्येदम् इति प्राप्नोति न तर्हि इदम् इदानीं भवति प्राष्ठ्यः इमाः प्राचर्यः इमात्र यत् प्रत्ययः न भवति भवति च विभाषा लुक् भवतु नाम भवति अत्र विभाषा लुक् वक्तव्य यदा लुक् तदा पृष्ठीति यदा नुक् तदा प्राष्ठीति एवं रूपेण द्वयमत्र स्यात् इति प्रश्नः अत्र जातः तदा उच्यते यद्येवं नार्थः लुका विभाषा तद्धितोत्पत्तिः यद्येवं नार्थः लुका अत्र लुक् करणस्य प्रयोजनं नास्ति तर्हि किं करणीयं विभाषा तद्धितोत्पत्तिः अत्र तद्धित प्रत्ययस्य विधानं विकल्पेन भवति यदा तद्युत्पत्ति तदा प्राष्ठित रूपं जायते यदा न तद्युत्पत्ति तदा प्राष्ठित रूपं जायते यद्यपि एवमपि लुग् वक्तव्य अत्र लुकपि वक्तव्य नहि अन्तरेण तद्धितस्य लुकं परार्थे शब्दः वर्तते अतः अत्र तादृशस्य स्वरूपस्य प्राप्तये एवं करणीयं भवति यदि पुरस्तस्यामेव पृष्ठशब्दः वर्तेत तस्मिन्नेव अर्थे पृष्ठशब्दस्य प्रयोगः स्यात् कथं पुनः तस्याम् एव अप्रतिष्ठमानायां पृष्ठशब्दो न वर्तते एवं रूपेण अत्र भूयान् विचारः अत्र वर्तते अत्र समयाभावात् अत्र विरम्यते अपरदिने एतस्मिन् विषये भूयसी चर्चा भविष्यति सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारत।